ये तान् निबोध द्विजोत्तम। नायका मम सैन्यस्य संज्ञार्थतां ब्रवीमिते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सौमदधिस्थ्य एव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहराणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं तदेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थितान् भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जय नयन हर्षं कुरु वृद्ध पितामह सिंहनादविनोदश्च शङ्ख दद्मो प्रतापवान् ततः शङ्खाश्च भैरश्च प्रणवानेकगोमुखः ससेवा अभ्यन्तत शब्दोस्तुमुलोऽभवत् ततस्वेते हये युक्ते महर्षि स्यन्दने स्थितो माधव पाण्डवाश्चैव दिव्यो शङ्खो प्रदत्मतु पाञ्चजन्यं ऋषिकेशो देवदन्तं धनञ्जय पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदर अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिर नकुलं सहदेवश्च सुघोषमणिपुष्पकौ काशश्च परमेश्वास शिखण्डी च महारथ धृष्टद्युम्नो विराटश्च शान्त्यकाश्च पराजित द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शङ्ख दद्मो पृथक् पृथक् सघोषो धातराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथ्वी चैव तुमुलो ह्यूनो नादयन् अथ व्यवस्थितान् राष्ट्रान् शास्त्रादभिकीध्वज प्रवृत्रे शस्त्रसम्पाते धनुरुद्यम पाण्डव ऋषिकेशं तदा वाक्यं मीहमाह महीपते अर्जुन उवाच सेनयोरुभयोः मध्ये रथं स्थापयाम्ययूत यावदेता निरीक्ष्येऽहं योद्धुकामानवस्थितान् केमर्या सह योद्धव्यं तस्मात् यो तस्माहं विवेक्ष्येऽहम् एतेऽत्र समागता धातराष्ट्र च दुर्बुद्धे योद्धे प्रियचिकीर्षव सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोः मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरुनिति ततः पश्यन्ति पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रा पौत्रान् सखीन् तथा स्वशूरासुरैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धु अवस्थितान् कृपया परयाविष्टो विषीदं त्रिदब्रवीत् अर्जुनोवाच दृष्टमेवं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशोष्यति वेपथुन्नश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं शस्त्रसं त्वक्चैव परिधायते न च शक्नोमि अवस्थातुं ब्रह्मतीव न चेमन
निमित्तानि च पश्यामि विपरातानि केशव न च श्रेयो पश्यामि हत्वा स्वजनं माववे न कार्क्ष्ये विजयं कृष्ण न च राज्यसुखानि च न राजनं गोविन्दं बुनितेन वा येषामर्थे काक्षरीतं नो राज्यं भोगसुखानि च त इमे व्यवस्थितान् युद्धे प्राणान् त्यक्त्वा धनानि च आचार्यं पितरं पुत्रा स्थतैव च पितामहा मातुला स्वसुरा पौत्रा शाला सम्बन्धिनस्तथा एतान् हन्तुं गच्छामि धात्र्योरपि मधुसूदन त्रैलोक्यराजस्य हेतो कीतुमहि कृते निहत्य धातराष्ट्रान् का प्रीतिस्नान् जनार्दन पापमेवाश्रयन् त्वं न त्वेन तानन्यय तस्मान्नायं वयं हन्तु धातराष्ट्रान् सम्बन्धवान् स्वजनं हि कथं हत्वा सुखी न श्यामं माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतस कुलक्षयं कृतं दोषं मित्रदोहे च पातकं कथं न ज्ञेयमस्माभिः पातां स्मानवित्रितं कुलक्षय कृतं दोषं प्रपंशय त्रिबुद्धिजनार्दन कुलक्षये प्रणक्षयन्ति कुलधर्मा सनातन धर्मनस्त्रे कुलं कृतं सर्वात्मनिर्मात्मदम् अधर्माभिभक्ष्णं प्रदिशयन्ति कुलस्त्रिया स्त्रीषु दृष्टासु वाष्णेय जायते वरशङ्करे शङ्करो नरकायैव कुलं ज्ञानाकुलस्य च पतिन्ति पितरो हर्षा लुप्तपिण्डो उदकक्रिया दोषरिते कुलं ज्ञाना वर्णशङ्कर्यकारके उत्साद्यनति जातिधर्मा कुलधर्माश्च शाश्वता उत्सन्नकुलधर्माणा मनुष्याणा जनार्दन नरके नियतं वासो भवन्तीत्यनुश्रुतम् अहो बत महापापं कर्तुव्यवस्थिता वयं यद्राज्यसुखलोभेन हन्तु स्वजनं हृद्यता यदि माम प्रतिकारं शस्त्रप्राणय दातराष्ट्रान् रणे हन्तिं सम्ये श्रेमतरं भवेत् संजय उवाच एवमुक्तान् अर्जुनसङ्ख्ये रथ उपस्थितोपास्थित विसृज्य सशरं चापं शोकसंविघ्नमानस ॐ स्वस्ति श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। संजय उवाच तन्तथा कृपयाविष्ठम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्युजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यमास्मगमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणै च मधुसूदन। इषुभिः प्रतियोत्स्यामि
पूजार्हा वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्म कतरन्नो गरीयो यद्वा जयेमे यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयसान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् न हि प्रपश्यामि ममापदुद्यात् यच्चोकमुक्चोषणमिन्द्रियाम् अवाप्य भूमावसपत्नवृद्धं राज्यं सुराणमपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यान्यवशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून गतांसूंश्च नानुशोचन्ति पण्डिताः न त्वेवांहि जातु नासन् न त्वं नेमे जनाधिपाः न चैव वन भविष्यामस् सर्वे वयमतः परम् देहिनोऽस्मि नवृत्या देहे कौमारै यौवनै जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तांस्ति तितिक्षस्व भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एवं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे अविनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषस्पार्थ कङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनै छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः अव्यक्तोऽयचिमन्त्योऽयम् अविकार्यो युमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं
तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवै जन्म मृत्युश्च च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवद्योऽयन् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्माधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्मं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति मे सम्भावितस्य चाकीर्तिर्मरणादरितीच्यते भयाद्रणादुपरतं मत्स्यन्ते त्वां महारथाः येषां च त्वबहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ते विहता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं महाप्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्टितां वाचं प्रवदन्त्यविपिष्टितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहरत चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावत् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा मत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपाणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि
फलं त्यक्त्वा मनीषिणः जन्मबन्धविमुक्ताः पद्मं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतिरितष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्यास्यति निश्चला समाधावचला बुद्धिस्तथा योगमवाप्स्यसि उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितिरि किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनास् सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितधीर्मुनिरुच्यते यः सर्वत्र निःस्पृहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मो ज्ञानीव सर्वशः इन्द्रियाणीन्द्रियार्थैभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निहारास्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गत्सञ्जायते कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिविभ्रंश बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानीन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यशु बुद्धिः पर्युपपश्यते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न भावयत् शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि च यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागतिर्संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्णमाणामचलप्रतिष्ठं समुद्रमापप्रवतिशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण कृष्ण हरे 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 कृष्णा। थैंक यू माता जी।
Next is Meena Mataji. अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। वाक्येण बुद्धिं मोहसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानं कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातो तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाचा प्रजापतिः अनेन प्रसयिष्यध्वं येषवोस्त्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायेभ्यो यो भुङ्क्ते स्थेन एव सः। यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पाप ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यो यज्ञकर्मः समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयतीत्यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परं नाप्नोति पूरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठस्तत्तद्देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तम् अवाप्तव्यं वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मां प्रजाः।
सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैकर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तोऽनुसूयन्तो मुच्यन्ते तेऽपि कर्मभिः एतद् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् अचेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनमिह वैरिणं धूमेनाव्रियते वह्निर्यथादर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् त्वम् इन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्णा हरे कृष्णा next chapter Vikas Prabhu can be ready. हरे कृष्ण। अत चतुर्थोऽध्यायः। श्रीभगवानुवाच एवं विवस्वते योग प्रोक्तवान्नहं व्ययं
विवस्वानमनवे प्राह मनुरीक्ष्वाकवे ब्रवीत् एवं परंपरा प्राप्तम् एवं राजर्षो युदु सकाले नेह महता योगो नष्ट परन्तप स एव मया त्वेद्य योग प्रोक्त पुरातन भक्तोऽसि मे सका चेति रहस्यह्योद उत्तमम् अर्जुन उवाच अपरं भवतो जन्म परजन्म विवस्वत कथमेत्वद्विजानीया त्वामौदो प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यं वेद सर्वाणि अत्ववेत्व परन्तपः अजोऽपि सन्वयात्मा भूतनामीश्वरोऽपि सन् प्रकृति स्वामधिष्ठाय सम्भवाम्यमामयः यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यं यो वेत्ति तत्त्वता त्वक्तां देह पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मय मामुपाश्रिता बहोः ज्ञानतपसा पूता मद्भावमागता ये यथा मा प्रपद्यन्ते तास्तथैव व्रजाम्यहं मम वर्तानुवर्तन्ते मनुष्यपार्थ सर्वशः काङ्कं च कर्मणा सिद्धि यजन्त इह देवता क्षिप्र हि मनुष्यलोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यमया सृष्टं गुणकर्म विभागशः तस्य कर्तारमापि मा विद्यकर्तारं व्ययम् न मामि कर्माणि लिप्यन्ति न मे कर्मफले स्पृहा इति मायोभिजानाति कर्मभिर्न स बध्यते एवं ज्ञातकृतकर्म पूर्वेरापि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वान्तरकृतं किं कर्मेति कमयोऽप्यत्र मोहिता तत्कर्मे प्रवेक्ष्याति यज्ञात्ममोक्षुषो शुभात् कर्मोऽपि बोधव्य च विकर्मण अकर्मण्यश्च बोधव्य गहना कर्मणो गति कर्मण्यकर्मय पश्ये दकर्मणि च कर्मय स बुद्धिमानुष्येषु युक्त कृत्तु कर्म कृतः यस्य सर्वे समारंभ कामसंकल्पवर्जित ज्ञानाग्निधि कर्मान्तमाहु पंडित बुहा त्वक्ता कर्मफलासंज्ञ नित्यतृप्तो निराशय कर्मण्यभिप्रवृत्तोऽपि तैव किंचित् सरोसि सः निराशरितात्मा तक्त सर्वपरिग्रह शरीरं केवलं कुर्नोषि किल्बिषः यक्षन् संतुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धैव सिद्धौ च कृत्तात्विन निबद्धते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यच्चायाचरत् कर्म समग्र प्रविलीयते भवन भवदो ब्रह्मग्नो ब्रह्मणहूतमं ब्रह्मणैव गत्यन्तो ब्रह्मकर्म समाधिना देवमेवापरे योगिन पर्युपासते ब्रह्माज्ञावपरे यज्ञनेवापुजुहति श्रोतान्दीनीन्द्रियाण्यन्ये संयमाग्निषु जुहति शताब्दीदिनविशेष इन्द्रियासु जुहति सर्वानीन्द्रियकर्माणि
प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो जुहति ज्ञानदीपते द्रव्ययज्ञास्तपोषग योगयज्ञास्ततापरे स्वाध्यायज्ञानयज्ञाय यज्ञसंशयसितव्रतः अपानो जुहति प्राणेन प्राणततापरे प्राणग्रतिरुद्ध्वा प्राणायामपारायण अपरे नियताहारा प्राणाय प्राणेषु जुहति सर्वेत्पेतु यद्विद्यो सर्वशिल्पशा यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातना नालोकोश यज्ञस्य कुन्तोष कुरुत्ससम् एवं बहुविध यज्ञा वितत ब्रह्मणोमुखी कर्म जानिन्वितानश सन्वन्मेव ज्ञात्वा विमोक्षसे ज्ञानैश्वत परन्तप सर्वकर्माखिल पाप्त ज्ञाने परिशिपापतते तन्द्वान्यतेन परिप्रश्नेन सेवव उपदेक्षान्ति ते ज्ञान ज्ञानी संस्ततदर्शिनः यज्ञान्वा पुनर्नर्मेह यास्मिषे पाण्डव एवं भूतानि शेषानु दृश्य मामहि अपि चेदसि पापेभ्य सर्वेभ्य पापकृतः सर्ववगानपुलेक्नैव वृजिन सन्तन्तरिषि यते दासी समृद्धोऽग्नि अर्जुनः ज्ञाग्नाग्नि सर्वकर्माणि भस्मसाङ्कृते ततः अनेन सङ्गस्य पवित्रमिह विद्यते तस्यं योगसि सिद्धद कालेनाग्निविदति श्रद्धावलाभां ते ज्ञान तत्पर संशयेन्द्रियः ज्ञानं लम्बपरां शान्ति मचिते तवचिति संशयात्मा विनश्यति न्यायलोकोऽस्ति परो न सुख संशयात्मनः संकल्पकर्मान ज्ञानसंगीतसंशय आत्मवन्त न कर्माणि निबन्धति धनञ्जय तस्मदर्जानुभूष हस्य ज्ञानक्षीणात्मनः शिष्यैन संशयो योग मतस्तोति भारतः ॐ तत्सदिति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीभगवान् अर्जुन उवाच संवादे कर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। 6th chapter मैत्री मयी माता जी। नेक्स्ट हाँ हरे कृष्णा। चैप्टर 5 कर्मयोग कर्म संन्यास योग अतः पंचमोऽध्यायः। अर्जुन उवाच संन्यासं कर्मणा कृष्णा पुनर्योग च संशसि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरौ भुवो तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयसन नित्यसन्न्यासी यो न द्वेष्टे न काक्षिते निद्वन्द्वहि महाबाहो सुखं ब्रह्मात्ममुच्यते। सांख्ययोगो पृथक् बालां
प्रवन्दति पण्डितः एकमाप्यास्थितः सम्य गर्भयोर्विन्दते फलम् यत्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मान्येत तत्त्ववेत् पास्यान् शृण्वन् प्रस्वन् जिघ्रान् आसनान् गच्छन् स्वसान् प्रपलान् विसृजान् गृह्णान् उन्नमीसान् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयान् ब्रह्मण्याधाय कर्माणि सङ्गतत्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तं कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयान् न कृतत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्मफलसंयोगं